सुगन्धिं पुष्टिवर्धनम् ॐ हौं ह्रीं सः ॐ भूवं भुवं सः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणये नमः ॐ खड्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिवयुक्ताय नमः अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शितिकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः ॐ कपर्दिने नमः ॐ कामालय नमः ॐ नृगासुरसूदनाय नमः ॐ मृगाधराय नमः ॐ ललाटाय नमः ॐ कालकालाय नमः ॐ कृपानिधे नमः ॐ भीमाय नमः ॐ भर्तुवासाय नमः ॐ मृगपाणिने नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः पुरुषाङ्काय नमः ॐ ऋषभारूढाय नमः ॐ भस्मधूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमोहियाय नमः ॐ त्रयमूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निजोयाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापते नमः ॐ हिरण्यरेतसे नमः ॐ दुर्दशाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ वर्गाय नमः ॐ गिरिधने नमः ॐ गिरिप्रियाय नमः ॐ कृतिवाससे नमः ॐ पुराहरते नमः ॐ भगवते नमः ॐ प्रमदाधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरुवे नमः ॐ योगेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपदे नमः ॐ स्थानवे नमः ॐ हरिवन्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्ते नमः ॐ अनेकात्मे नमः ॐ सात्विकाय नमः ॐ शुद्धगुराय नमः ॐ शाश्वताय नमः ॐ खण्डपरशवे नमः ॐ अजयाय नमः ॐ पाशविमोचनाय नमः ॐ रुडाय नमः ॐ पशुपते नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पुरुषदन्तविदे नमः ॐ अव्यग्राय नमः ॐ दक्षादोहराय नमः ॐ हराय नमः ॐ भगवनेत्रभिजे नमः ॐ अव्यक्ताय नमः ॐ सहस्राय नमः ॐ सहस्रदे नमः ॐ अपवर्गप्रदाय नमः।